विंशति वत्सरेभ्यः प्राक् काकिनाड मध्ये शतावधाने मंडपेट पोदाम वस्तावा चिलक చెరువు సత్యనారాయణ శాస్త్రి इति महान् संस्कृतावधानी एते महान्तः एते दत्तवन्तः मंडपेट एकां कथामपि शृण्वन्ति स्म त्यज्यते कथा मंडपेट पोदां वस्तावाचिलका इति एतैः पदैः वर्णनीया संस्कृते श्रीचक्रस्वरूपिणी माता वर्णनीया भवति तत्र शिखरणीवृत्ते एव वर्णनीया इति नियमः शिखरणीवृत्ते मंडपेट तान नान दीर्घ इति व्यवस्था कुत्रापि न भवति तनानानाना तननननना तानननना एवमेव भवति तत्र गणानां रीतिः एवमेव तपोदान्ते पोदां मंडपेट इति व्यस्तीकृतं मया तपोदान्ते भक्ते कुरु कुरु दयां तद्धृदयमण्डपेटत्वं नित्यं भगवति शिवानन्दलहरि तद्धृदयमण्डपे अटा संचरा मंडपेट पोदां तपोदान्ते भक्ते कुरु कुरु दयां तद्धृदयमण्डपेटत्वं नित्यं भगवति शिवानन्दलहरि शिवस्तावानेव वस्तावा तेलुगु पदं शिवस्तावानेव त्वयि गत महाशक्ति विभवः वयं केवास्तोतुं शुभरुचि लकारार्णनिलये चिलका इति शुभरुचि लकारार्णनिलये एवं मातरं स्मृत्वा